यदेको शृणोत्यरकमो शृणोति अहित्रवेण सुमतस्य पन्थामिति स्वाहा। अतरुर्नाद्यमानः जननादाभितामः षष्ठत्रकोशकावलगाः शुक्लकृष्णौ च सात्विकौ स्वाहा। आरागस्त्रैर्वरदक्षः सन्तोषभिः सह संवत्सरस्य सवितुः वैषवृत्तसमस्वतः स्वाहा। अमो नादयतेत्यन्यान् अमो पश्यपरिरक्षः एतावाजः प्रयुज्यन्ते यत्रैतदुपदृश्यते स्वाहा। एतदेव विजानीयात् प्रमाणकालपर्यये विशेषन्तमक्ष्यामः ऋतूनां स्वाहा। शुक्लमासारुद्रगणः ग्रीष्मेण वर्तवेदः निजहं पृथिवीमो सर्वः ज्योतिषा प्रतिक्षेण स्वाहा। विश्वरूपाणि वासागोसि आदित्यानां निबोधत संवत्सरेण कर्मफलं वर्षाभिर्ददागोसः स्वाहा। अदत्त्वादप्रतिक्षैव तत्त्वापीनैव दृश्यते स्वाहा। सीतेन युधैव रुद्रक्षैव दृश्यते स्वाहा। नादयते क्रोधस्यैव श्याम्यतश्चास्य चक्षुषी स्वाहा। या वै प्रजाभ्यः दृश्यन्ते संवत्सरात्ताः दृश्यन्ते या प्रतितिष्ठन्ति संवत्सरे ताः प्रतितिष्ठन्ति वरुषाभ्य इत्यर्थः स्वाहा। अक्षतत्वार्थस्यैव प्रसन्ने कणीनिघे आन्तेनात्कणं नास्ति बहूनां तन्निबोधत स्वाहा। कनकाभानि वासागोसि महतानि निबोधत अन्नश्रीतमुज्मीत अहं वो देवरप्रद स्वाहा। एतावानप्रदृश्यन्ते शरद्यत्रोपदृश्यते स्वाहा। अभिधोमन्त्रोऽभिघ्नन्तैव माधवन्तो स्वाहा। अमृतोदयशुभकमिव सन्नद्धाः सहसदृशेः अबद्धस्तैर्वस्तिबन्धैर्व विशिखासर्कमर्दिनः स्वाहा। अक्रुद्धस्य योच्यमानस्य क्रुद्धस्य रोहिणी एव तच्चक्षुषी विद्यात् अक्षयोऽक्षमणोरिव स्वाहा। दुर्भिक्षं देवलोकेषु मनोनामदं गृहे एतावाजः प्रवदन्तीः वैद्युतो यान्ति स्वाहा। आज्ञः यः देविकामपरिपश्यन् तस्यैषा भवतः स्वाहा। इहेह वस्वतपः मरुतः सर्वसम्पदा आवृते स्वाहा। वासागोसि अस्थिवज्रसृग्भिजा विश्वे देवान् प्रहरन्ति अग्निजिह्वा अदृश्यत स्वाहा। दैव देवो नमत्यः राजा वरुणो विभो नान्यन्नेन्द्रोपमानः मातृकच्छन विद्यते स्वाहा। दिव्यसेवासुराग्निः पृथिव्यामुपलासता तस्येन्द्रोऽमृतरूपेण धनुज्यामक्षरस्वयौ स्वाहा। तदिन्द्रधनुर्यज्ञौ अभ्रमन्ने दृश्यते एतदेव बालहस्तस्य एतद्रुद्रस्य धनः स्वाहा। रुद्रस्य देव धनुराग्निः सरहुद्विवेश सप्रवज्ञो भवतु तस्माद्यः सप्रवज्ञेन यज्ञेन युते रुद्रस्य शिशिरः प्रतिष्ठाति नैवको रुद्र आरुहो भवति य एवं वेद स्वाहा। ज्योतिरश्चात् शिशिरः प्रदृश्यते नैवरोपन्नवासकोसि अचक्षुः प्रतिदृश्यते स्वाहा। अन्योन्यन्तमहिगुस्रावः ततस्तद्देव लक्षणो लोहितोक्षिषानुशीर्षिः सूर्यस्योदयनं प्रति स्वाहा। पङ्करोषं पङ्करोषु जानुका जानुकामेऽन्यञ्जलिका अमीवानुपादुदागिरः स्वाहा। तस्मै सर्वात्मो नमन्ते मर्यादागरकात्रप्ररोधा य एवं वेद सकलसंवत्सर एतैः सेनानीभिः सह इन्द्राय सर्वान् कामानभिवहति सद्रप्सः तस्यैषा भवति स्वाहा। अवद्रप्सो अगोषमते प्रतिष्ठतो यानकृष्णो दशभिः सहस्रैः आवर्तमिन्द्रस्याधमन्तौ उपस्सहितन्तरुणाभद्रामिति स्वाहा। एतैवेन्द्रस्यानुजातः परिपृच्छति पृथिव्यकोषमति कामन्ववत्सरः संवत्सरो दिवञ्च नैवं विदुषाचार्यान् देवाचरौ अन्योन्यस्मै दृश्यातः यो दृश्यति पश्यते स्वर्गान् लोकान् विद्युन्मण्डलानि सूर्यमण्डलान्याख्यायिकाः अतोऽर्थमोदरवदना स्वाहा। आरोगो भ्राजप्रदरः सुन्दरो ज्योतिषे मानविभासः तस्मै सर्वे दुर्वादवन्ति ऊर्जं दुहानानपस्फलन्तैः तस्य गोष्ठवः समहावेरं दधाति तस्यैषा भवति। इन्द्रियावत् पुष्कलं चन्द्रभागो सूर्याच्युता सत्त्वदागो तस्मिन् राजानमधीश्वयेव विधिः स्वाहा। ते अस्मै सर्वे कश्यप ज्योतिर्लभन्ते तान् भवति स्वाहा। प्राणो देवानि त्रयदेवानि प्राणाः सूर्यादित्याचार्याः। अनैर्नादास्यायनः सदगणश्चक्रार्थिः आयुष्वेदयोगस्य वलिः उभो स्वाहा अवसुभे सूर्यमण्डलमकर्णां गार्ग्यप्राणाः गच्छन्तमहादेवं एकं जागरणं स्वाहा जागरणमलङ्गाहने तिष्ठन्नादवन्ति तस्मात् हस्कृतवाः आहुत्रेतरे तस्मात् स्वाहा एषा भवति सप्तसूर्यानुप्रविष्टाः तान् वेददक्षिणावानो ते अस्मै सर्वे घृतमादवन्ति स्वाहा तेषामेषा भवति स्वाहा सप्तदिशो नानासूर्याः सप्तहोतारवन्दिनः देवादित्यानि सप्तः तेभिः स्वाहा तस्याः करोति एतदैवावृताः तस्यैषा भवति यद्याव इन्द्रिये सुगोषं भूमिः उतस्यो सूर्याः अनजातमक्षरमसि नारायणकालो नानासूर्यमो स्वाहा स्वाहा एषा भवति स्वाहा सूर्य आत्मा स्वाहा वेदमखण्डविशसे वायुः संवत्सरः वाग्देवरात्रि उमादानवस्यता स्वाहा अथमादामुहूर्ताः मेधासुरभिस्तः वेमां यदितो यान्ति कालाभ्यन्ते आपसूर्ये समाहिताः अभ्रान्यमप्रपद्यन्ते विद्युत्सूर्ये समाहिताः इदं जालविदवति स्वाहा स्वाहा। अनाहवस्वतपसः यज्ञमहदोधूपयः सावयोर्मयधाश्चेत्येते एते मेषुर्विषग्नाः पञ्चन्याः सप्तपृथिवीमभिवर्धन्ति वृष्टिभिर्ये एतयोः त्रिपरीताः सप्तभिर्वादेर्वीर्ताः अमोलोकाभिवर्धन्ति तेषामेकाभवति स्वाहा समानमेतुर्गणो उच्चैश्च वजाहभिः भूमिं पञ्चन्याजिन्वन्ति निमञ्जन्मञ्जन्महिगति विलक्षणं भूतगणो विश्वे देवा उपासते हरियमस्य गोप्तारो यमदग्निमकुर्वता यमदग्निराज्ञागते छन्दोभिसुधैः काण्डस्सोमसुतादः ब्रह्मणा वीर्यावता शिवाय प्रतिरोधिहस्ताः तच्छयोदारणीमहे कातुयज्ञाय कातुयज्ञपतये देवे स्वस्तिरस्तः स्वस्तिर्मानुषेभ्यः सिन्धुष्पदे स्वाहा सोमपा सोमपा यद्रगतव्याख्याता स्वाहा सहस्रहृदयं भूमिः परमव्योमधातुमतो अश्विना भुज्यो न सत्या विश्वस्य चतुष्पदि याया भूमिपदं व्योमा यशनन्दा अदुर्गतः पुत्रो बृहस्पतिरुद्धः शरणागिरिस्त्रीभूमिः स्वाहा शुक्रं वा मन्यदं वा मन्यदो विश्वलोकयः नित्यौरवस्तः विश्वाहि मायावसत्सामो भद्रावां स्वाहा पादाद्योनितो निधानौ या वा भूमिः नमस्कृतखारु तावश्विना आसभाः मे शुभत्पदि आगतो सूर्याः तिग्रह भद्रश्रामनेघे नगन्नकश्यपप्रवाह तपोहन्नभिरा धर्मदेभिः अन्तरिक्षपृष्ठनवोदराभिस्ताः यस्ताक्षमसरः धर्मयुद्धे आसज्ञा भद्रमोहदुपतङ्गैः त्रिभिरथैः सदभिषश्रैः सवितानमिदं अनुबन्धादशां बलः आम्बोषं परस्यैव सवितानमिदो स्वाहा त्रिकोशुद्धं विदित्वैव भुजो अन्वेषुद्रोक्रियान्तौ आयुषोजान् सोमसंसुजो सदग्रामस्तमो ज्योत्योतः आयोगापिपाति तद् सदग्रामस्तवाक्ये जन्ये अक्षदानविदाश्रये स्वाहा अन्ये सर्वज्ञास्तः एवं वेदोस्ताश्रा ते एतेभ्यो पृथिव्याः अहर्कर्मन्धादे स्वाहा निरो निरोत्सावः रात्रे पृथिव्याः रात्रिः ताविशिष्टौ दम्पती एवं भवति स्वाहा तयो निरो वत्सौ अग्निश्चादित्यश्च रात्रे वत्सः प्रेरणादित्यः अह्नोऽग्निः ताम्रो अरुणः ताविशिष्टौ दम्पती एवं भवतः तयो निरो वत्सौ रुद्रस्य वैद्युतश्च अग्नेरुणः वैद्युतादित्यश्च ताविशिष्टौ दम्पती एवं भवतः तयो निरो वत्सौ रुद्रस्य वैद्युतश्च अग्नेरुणः वैद्युतादित्यश्च दम्पती एव भवतः तयो निरो वत्सौ पुष्पादिनिहारश्च रुद्रस्योष्मा वैद्युतस्य निहारः तौदावेव प्रतिपद्येते स्वाहा सूर्यगोरात्रे गर्भिणे पुत्रेण सम्पद्यते तस्या वा इति उत्पन्नौ यत्रात्रो रश्मयः यथागो गर्भिण्या विपणौ एवमेतस्या उर्वश्च स्वाहा प्रदेशो प्रदेशात् भवति एवं वेद स्वाहा चेति आदित्यपुण्यस्य वत्सः अभवित्राङ्गः स्वाहा पवित्रमन्तः परिवाजमानते निरीशां प्रत्नोऽभिरक्षतु प्रदौ हस्तमुद्रमेण स्थिरोदधे धीराक्षय वृद्धये स्वाहा स्वाहा पवित्रं देवतं ब्रह्मणस्पते प्रभुद्धात्राणि पर्ये विष्णुतः रामोऽस्ते सुधा नैवहिं स्वाहा असुसुद्धेर्वक्षुः त्रयसप्तान्तश्चितो सर्वे त्रयोगस्त्यश्च नक्षत्रेषु कृतौ देवस्य भोजनौ श्रेष्ठगोचरमधातमौ ब्रह्मणस्य धीमहि अपागुभद्रदातृभेन सर्वान्निवोऽन्धः अग्नन्तान्यभवन्धुषे अस्त्यस्थरां भविष्यामः नाम नामैव नामये स्वाहा स्त्रियस्मि स्थावरोऽस्मि धर्मः यदिक्षेष्टाहेन मया भूतानि यक्षदा भजमो भूतानि मनोपञ्चास्म्यहं विभुः त्रियसती तावन्मे भूताः अस्य क्षमानुरेन्दः कविर्यं पुत्रस्य हिमालयेन यस्ताविदानात् सवितपिता स्वाहा अन्धो मणिमविन्दो तवनमलिलापयदो अग्नेव प्रत्यमुञ्चदो तमनिपाहस्रा स्वाहा ऊर्ध्वोर्वाक्षाखौ वृक्षजो विधर्मप्रति प्रविशेद यत् प्रविशेद उदोदरिता प्रविशेद तत्संभवस्य व्रतौ स्वाहा। आत्मस्तेन सन्तिष्ठा एकाश्वमे गजोजनौ एकविक्रमे आदधाय विभो रश्यतं व्यथते आस्याक्षो धृतति श्वेतान् रोहितानुष्ठाग्नेः एकया च तस्मिश्चस्वभूते आभ्यां विश्वविश्वभयत्रिभूषदाय निगद्भिर्वायुहितां स्वाहा। आदर्श्व प्रदर्श्व उत्तमाधमसन्धम आदित्येन्द्रवर्णानां तद्भवादेः पुमान् स्वाहा। शरङ्गुले आयानन्दनया ग्रेज्ञौ स्वाहा। ब्रह्मासहस्राणि वर्गेण दृश्यते एवमेतन्निबोधः स्वाहा। आमन्त्रेण हरिभिः यायमनुरणभिः मात्रागेन्द्रियवर्णपाशनः सर्वेवताहि स्वाहा। मामन्त्रेण हरिभिः यायमयोरणभिः मामागेन्द्रियवर्णपाशनः सर्वेवताहि स्वाहा। गणेशमहाधिष्ठ सर्वे समागतैः कालयहस्मामन्नैः इन्द्राय स्वाहा। अनिर्वृद्धाश्चवसनः कालश्वेतर्गदृगः संवत्सरो विशोभर्णैः नित्यास्ते वदनाः समस्ताः। सुब्रह्मण्यो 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 इन्द्रागच्छ हरिवागच्छ मेधागतेः मेघवृष्णस्क्लेने स्वाहा। गौरवस्कन्धयाय जाना कौशिक ब्राह्मण गौतमब्रह्मण स्वाहा। अरुणाश्वायागताः भगवः अष्टौ दिग्वासलोकयः निश्चयातवेदाश्चेद्येते स्वाहा। ताम्राश्वास्ताम्रवरधाः ताम्रवर्णास्तास्ताः सङ्गहस्ताः इदो रुद्राः इतरुस्थानं स्वाहा। बृहस्पतिसुविदाय विश्वरूपे व्यागतां पथेनोदकमपरां अप्सुराय दत्तयोः स्वाहा। उक्तो वेगो वा सामुसिता कालावैवानप्रतीच्य आसाद्यायित्यश्विनोः गोत्रश्चेदङ्गरोधीति आदिक्षौरभिणामेवागुंसा चक्रे तस्यैनाभवति स्वाहा। आश्रय विद्युति ब्रह्मण उदीर्णमसि स्वाहा। ब्रह्मण उदीर्णमसि स्वाहा। ब्रह्मण आस्तर्णमसि ब्रह्मण उपस्तर्णमसि स्वाहा। स्वाहा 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 स्वाहा। स्वाहा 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 स्वाहा। चौदह सर्वेषां भूतानां प्राणानादारामयति मामे प्रजायामापशूना मामो प्राणानादायोगा स्वाहा। असोयो समेति सर्वेषां भूतानां प्राणानादायास्तमेति मामे प्रजायामापशूना मामो प्राणानादायास्तका स्वाहा। असोय आपूर्यति सर्वेषां भूतानां प्राणे आपूर्यति मामे प्रजायामापशूना मामो प्राणेनापूरिष्ठा स्वाहा। असोयो भक्षीयति सर्वेषां भूतानां प्राणेन भक्षीयति मामे प्रजायामापशूना मामो प्राणेनापक्षेष्ठा। सर्वेषां भूतानां प्राणेन प्रसर्पं दिरोत्सर्पं च मामे प्रजायामापशूना मामो प्राणेन उपसर्पोत्सर्पं स्वाहा। इमे मासाश्चान्तमासाश्च सर्वेषां भूतानां प्राणेन प्रसर्पं दिरोत्सर्पं च मामे प्रजायामापशूना मामो प्राणेन उपसर्पोत्सर्पं स्वाहा। मातरः सर्वेषां भूतानां प्राणेन प्रसर्पं दिरोत्सर्पं च मामे प्रजायामापशूना मामो प्राणेन उपसर्पोत्सर्पं स्वाहा। हरिओं संवत्सरः सर्वेषां भूतानां प्राणेन प्रसर्पं दिरोत्सर्पं च मामे प्रजायामापशूना मामो प्राणेन प्रसर्पोत्सर्पं स्वाहा। यमः सर्वेषां भूतानां प्रसर्पं च मामे प्रजायामापशूना मामो प्राणेन प्रसर्पोत्सर्पं स्वाहा। यमः सर्वेषां भूतानां प्राणेन प्रसर्पं दिरोत्सर्पं च मामे प्रजायामापशूना मामो प्राणेन प्रसर्पोत्सर्पं स्वाहा। ओम भूर्भुवः स्वाहा। आदित्यानागस्थाने तदेवता भानुस्वाहा संसारस्य सविरुः आदित्यानागस्थाने तदेवता भानुस्वाहा ओम भूर्भुवः लक्ष्मयो स्वाहा आरोग्यस्य स्थाने तदेवता भानि राजस्य स्थाने तदेवता भानि पदस्य स्थाने तदेवता भानि पदकस्य स्थाने तदेवता भानि पतनस्य स्थाने तदेवता भानि ज्योतिषस्य स्थाने तदेवता भानि विभासस्य स्थाने तदेवता भानि कश्यपस्य स्थाने तदेवता भानि ओम भूर्भुवः स्वः आपो वो विधरं मानो विधरगो रे भो स्वाहा अथवायोरेकादशप्रशस्तेकादशस्य स्वाहा प्रप्राणमानानागोरुद्राणागस्थाने तदेवता भानि वैदत्तनागोरुद्राणागस्थाने तदेवता भानि मातृलेचनानागोरुद्राणागस्थाने तदेवता भानि भजनानागोरुद्राणागस्थाने तदेवता भानि परिगानागोरुद्राणागस्थाने तदेवता भानि श्यामानागोरुद्राणागस्थाने तदेवता भानि कपिलानागोरुद्राणागस्थाने तदेवता भानि अदलोर्यानागोरुद्राणागस्थाने तदेवता भानि ऊर्ध्वानागोरुद्राणागस्थाने तदेवता भानि अमृतनागोरुद्राणागस्थाने तदेवता भानि वैद्यनागोरुद्राणागस्थाने तदेवता भानि प्रभ्राजमानीनागोरुद्राणागस्थाने तदेवता भानि वैद्यनागोरुद्राणागस्थाने तदेवता भानि आयुर्वैद्यनागोरुद्राणागस्थाने तदेवता भानि रत्नानागोरुद्राणागस्थाने तदेवता भानि रुद्रानागोरुद्राणागस्थाने तदेवता भानि श्यामानागोरुद्राणागस्थाने तदेवता भानि कपिलानागोरुद्राणागस्थाने तदेवता भानि अलुतोयनागोरुद्राणागस्थाने तदेवता भानि ऊर्ध्वानागोरुद्राणागस्थाने तदेवता भानि भगवतीनागोरुद्राणागस्थाने तदेवता भानि वैद्यनागोरुद्राणागस्थाने तदेवता भानि ओम भूर्भुवः स्वः पूर्वदिश्यस्य स्थाने तदेवता भानि जातवेदसोपदिश्य स्थाने तदेवता भानि स्थाने तदेवता भानि अजिराप्रभौ उपदिश्यस्य स्थाने तदेवता भानि वैश्वानरस्यापरस्य स्थाने तदेवता भानि नर्यासोपदिश्यस्य स्थाने तदेवता भानि स्थाने तदेवता भानि स्थाने तदेवता भानि ओम भूर्भुवः स्वः स्वाहा दक्षिणपूर्वस्यादिशुभ्य नरकः तस्मान् न परिवाहि दक्षिणापरस्यादिशुभ्य नरकः तस्मान् न परिवाहि उत्तरपूर्वस्यादिशुभ्य नरकः तस्मान् न परिवाहि उत्तरापरस्यादिशुभ्य नरकः तस्मान् न परिवाहि आयुष्मन् संवासरायुर्याय हे स्वाहा इन्द्रभोगा भवतः पुरस्तात् मनोजवदम् स्वाहा पुष्पवान् प्रजावान् पुष्पान् भवति चन्द्रमावान् पुष्पं पुष्पवान् प्रजावान् पुष्पान् भवति एवं वेद स्वाहा योपामायुधं वेद आयुधवान् भवति अद्यपामायुधम् आयुधवान् भवति योऽद्य वेद आयुधवान् भवति एवं आयुधम् आयुधवान् भवति एवं वेद स्वाहा योपामायुधं वेद आयुधवान् भवति वायुपामायुधम् आयुधवान्। वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवं वेद स्वाहा योपामायतनं वेद आयतनवान् भवति असौ वै तमन्नभानायतनम् आयतनवान् भवति योपश्रवण आयतनं वेद आयतनवान् भवति आपो वा अमुश्रवण आयतनम् आयतनवान् भवति य एवं वेद स्वाहा योपामायतनं वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यः चन्द्रमद आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमद आयतनम् आयतनवान् भवति य एवं वेद स्वाहा योपामायतनं वेद आयतनवान् भवति नक्षत्राणाम् आयतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनम् आयतनवान् भवति य एवं वेद स्वाहा योपामायतनं वेद आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यो पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेद स्वाहा योपामायतनं वेद आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यो संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेद स्वाहा योत्सनावप्रतिष्ठितां वेद प्रत्येव तिष्ठति इमेव योगात् सुप्रतिष्ठिताः देहाभ्यनोता स्वाहा अपागौरसमुदयो सन्तो सूर्येषु समाभृतो अपागौरसमुदयो तम्बो गृह्णामि तमनिद स्वाहा इमेव योगापागौरसः ते पुष्पिणाद्ये समाभृता स्वाहा यावदेवत्र अपागो यत्पागौरलग्नं पुष्करवन्नै पुष्करदन्नै पुष्करेन्द्रकुतीर्या तस्मिन् विहायते अद्य प्रलयोपराधाय स्वाहा ब्रह्मवादिनो वदन्ति तस्मात् प्रणेयमण्यशीयते सा प्रणेयमुक्तयं जयते अतो भुवनेभ्यनाहितागिरेताः अपवित एता अभीष्टकामदाय स्वाहा अग्निहोत्रेदशवर्णमातयोः सुबन्धेनात्रमास्येषु अधोबाहुः सर्वे कलश्वति स्वाहा एतत्त्वाः समज्ञन्ते सत्यमज्ञन्मानः संवत्सरं प्रत्यक्षेण स्वाहा कमज्ञन्ते सावित्रमज्ञन्मानः अम्मादित्यं प्रत्यक्षेण स्वाहा कमज्ञन्ते नारिकेलमज्ञन्मानः प्राणाः प्रत्यक्षेण कमज्ञन्ते जातहोत्रेमज्ञन्मानः ब्रह्म प्रत्यक्षेण स्वाहा कमज्ञन्ते वैकुण्ठमज्ञन्मानः शरीरं प्रत्यक्षेण स्वाहा कमज्ञन्ते उपानवाक्यमाशुमज्ञन्मानः इमान् लोकान् प्रत्यक्षेण स्वाहा कमज्ञन्ते उपामज्ञन्मानैते एवादो यतश्चापदश्चापदे भाते नमृते स्वाहा यो अजैर्विधोजा वेदा विध्रुवान् भवति भोमा अजैर्विधोजाः विध्रुवान् भवति एवं स्वाहा सर्वमेव प्रजापतिरेकः पुष्करपन्ने समभवतु तस्यां कर्मणिकामस्समवत्सदा इदवंसजे विदे तस्मात् मनसाभिगच्छति तद्वाचापदते तत्कर्मणा करोति तदेषाभ्यनोक्ता स्वाहा तदग्रे समवर्तदाधि मनसोरेतः प्रथमयदाति एतोपभवतजितरविन्दं स्वाहा उपैनन्दपदवनति कामो भवति एवं वेद स्वाहा पुरुष्वेद स्वाहा स इद आदायातः अंजलिना पुरस्तादुपादधात् एवाच्येवेते तदा दिशोदृष्टता प्राचीः स्वाहा उपादधाय एवाच्येवेते वा अतिरुदृष्टता दक्षिणादिक् स्वाहा अधारणकेतु पश्चादुपादधात् एवाहिवायो इति ततो वायुविदृष्टता प्रतीतिः स्वाहा केतुरुत्तरपदाधात् एवाहेन्द्रेति ततो वायुन्द्रवदृष्टोऽसोदेति स्वाहा अधारणकेतु पश्च उपादधात् ततो वै पुरुषोदृष्टोऽसोदेति स्वाहा अधारणकेतु परिष्टादुपादधात् एवाहि देवा इति ततो देवमनुष्या पितरः सोऽर्धाधिक् स्वाहा तदेजाभ्यनोक्ता स्वाहा सर्गाः स्वाहा आत्मनाथान् विधायात देवानुप्रामिष स्वाहा तेजाभ्यनोक्ता स्वाहा। प्रथमजातस्य आत्मनात्मानमभिसंनिवेशे स्वाहा सर्वमवरुध्याद्देवान् एवं वेद स्वाहा चतुष्टय आपो गृहादि चत्वारि वा भागरूपाणि विद्युदोकयन्तर्वृत्तेनान्यवावृद्धे स्वाहा ब्रह्मास्यसनः स्वाहा भूप्यागृहादि तादक्षिणतो दधाति एतावेते तस्मै एवास्य दक्षिणतो दधाति तत्पादक्षिणोद्धत्ते स्वाहा स्थावरागृहादेता पश्चादुर्हादे प्रतिष्ठावे स्वाहा स्वाहा वहन्तीर्गृह्णाति तावतरतो दधाति ओधावा एता वहन्तीर्वोद्गतेर्व आगोदतेर्वधामतेः देवाभ्यो नञ्जायते वरुन्धे स्वाहा अम्बा एतवर्णानि स्वाहा तदेनाभ्यो स्वाहा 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 अधो आहुः सर्वेषु कलुष्य स्वाहा स्वाहा। स्वाहा। ओम सूर्यादित्यों स्वाहा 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 ओम सूर्यादित्यों स्वाहा। भास्कराय विद्महे महात्रिकराय धीमहि तन्नो आदित्यः प्रचोदयात्। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं वीरं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहं स्वाहा। ओम उग्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युर्नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युर्नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युर्नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युर्नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युर्नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युर्नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युर्नमाम्यहं स्वाहा। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युमृत्युं नमाम्यहं स्वाहा। वज्रनखाय विद्महे कुष्ठाय धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। नारसिंहाय नमः। पत्नी च धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ जगदम्बायै च विद्महे नागेश पत्नी च धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ जगदम्बायै च विद्महे नागेश पत्नी च धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। ॐ जगदम्बायै च विद्महे नागेश पत्नी च धीमहि तन्नो नारसिंहः प्रचोदयात् स्वाहा। जय हो माता श्री अनसूया राजराजेश्वरी श्री परात्पर स्वाहा। जय हो माता श्री अनसूया राजराजेश्वरी श्री परात्पर स्वाहा। ॐ जय हो माता श्री अनसूया राजराजेश्वरी श्री परात्पर स्वाहा। ॐ दयामूर्ते विद्महे अनसूया ध्वजाय च धीमहि तन्नो हैमवती प्रचोदयात् स्वाहा। ॐ दयामूर्ते विद्महे अनसूया ध्वजाय च धीमहि तन्नो हैमवती प्रचोदयात् स्वाहा। ॐ दयामूर्ते विद्महे अनसूया ध्वजाय च धीमहि तन्नो हैमवती प्रचोदयात् स्वाहा। ॐ हैम नमो हैम श्री हैम जय हैम स्वाहा। ॐ हैम नमो हैम श्री हैम जय हैम स्वाहा। ॐ हैम नमो हैम श्री हैम जय हैम स्वाहा। ॐ नागेश्वराय विद्महे सूर्येश्वराय धीमहि तन्नो जगत्पिता प्रचोदयात् स्वाहा। ॐ नागेश्वराय विद्महे सूर्येश्वराय धीमहि तन्नो जगत्पिता प्रचोदयात् स्वाहा। ॐ नागेश्वराय विद्महे सूर्येश्वराय धीमहि तन्नो जगत्पिता प्रचोदयात् स्वाहा। अनसूयेश्वर नमो नमः श्रीनागेश्वर नमो नमः स्वाहा। अनसूयेश्वर नमो नमः श्रीनागेश्वर नमो नमः स्वाहा। अनसूयेश्वर नमो नमः श्रीनागेश्वर नमो नमः स्वाहा। नागेश्वराय नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भृगुत्रायै निरता प्रणता स्मृता। गौरी विमानसलिलानि दक्षत्ये कपदे सानुष्पदे अष्टापदे नममुदे बभूवे सहस्राक्षराक्रमे व्योमन्। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ॐ महत्वानी च विद्महे ब्रह्मपत्नी च धीमहि तन्नः सरस्वती प्रचोदयात्। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। वैश्वानराय विद्महे लालीलाय धीमहि तन्नो अग्निः प्रचोदयात् स्वाहा। అందరూ కూడా అగ్నయ ఇదం నమః అని లేవండి. అగ్నయ ఇదం నమః. అదతేర్వముక్తస్థాః సరస్వతేర్వముక్తస్థాః దేవసవితః కాసావీః. ఈశాన్యం దగ్గర మొదలుపెట్టి ఈశాన్యంతో ఆపేయాలి. చూడండి ఇలా